पुरिजाद् लुखौ च इति सूत्रं तत्र कुलिज परिमाणवाचकशब्दः कुलिजान्तात् द्विगोः सम्भवति इत्यादिषु अर्थेषु लुक् खौ वास्तः इति उक्तं. लुक् खौ वास्तः, लुक् लोपः इति एकः पक्षः, खप्रत्ययः इति अपरः पक्षः. खप्रत्ययान्तशब्दः अपि भवति, लुप्तप्रत्ययान्तशब्दौ अपि भवति. तत्र कुलिजान्तात् लुक् लोपः अपि भवति पक्षे, अन्यथा खप्रत्ययः अपि भवति इति उभयता रूपाणि भवन्ति. चकारग्रहणात् ष्ठञ्च, चकारग्रहणात् ष्ठञ्च इत्युक्ते लुक् लोपपक्षः एकं रूपं, खप्रत्ययपक्षे अपरं रूपं, ष्ठन् प्रत्ययपक्षे तृतीयं रूपम्. एवं त्रैरूप्यम् अस्ति तत्र इति आशयः. उलिजान्तात् द्विगोः सम्भवति इति अर्थेषु लुक् खौ वास्तः चात् ष्ठञ्च. लुकभावे ठञः श्रवणम् इति, लुकभावे ठञः श्रवणम् इत्यपि भवति. तर्हि चत्वारि रूपाणि भवन्ति. ओ, तर्हि प्रथमतः पश्यामः वयं यदा द्विकुलिजी इति रूपमस्ति, द्विकुलिजीना, द्विकुलिजिकी, द्वैकुलिजिकी इति रूपम्. एवं चत्वारि रूपाणि सन्ति तत्र. प्रथमं रूपमस्ति, क्रमशः पश्यामः, द्विकुलिजी इति रूपं. द्विकुलिजी इति द्विकुलिजशब्दः ठञ्, द्विकुलिजशब्दात् ठञ्, औत्सर्गिक ठञ्, तस्य लुक् लोपः, पक्षे लुक् लोपः, लुक् लोपे तत्र किं भवति, द्विकुलिज इति शब्दः, पुनः द्विगोः इति सूत्रेण तत्र ङीपप्रत्ययः, एवं द्विकुलजशब्दात् ङीपप्रत्यये तत्र द्विकुलिजि इति एकं रूपं लुक् पक्षे, लुक् लोपपक्षे, वैकल्पिकं विकल्पेन लुक् लोपः. तदनन्तरं द्वितीयं रूपमस्ति द्विकुलिजीना इति रूपं, खप्रत्ययान्तः शब्दः, खप्रत्ययान्तं रूपम्. द्विकुलिजी, द्विकुलिचशब्दः, तस्मात् खप्रत्ययः, ततः ईन आदेशः, टाप् प्रत्ययः, द्विकुलिजीना इति रूपं भवति तद्. अहम् इदानीं पूर्णप्रक्रियां न वदामि, भवन्तः जानन्ति, रैट्? द्विकुलिजीना इति अर्थात् द्विकुलिच, खा इत्यस्य ईन, तदनन्तरं टाप्, द्विकुलिजीना. द्विकुलिजिकी इति रूपं भवति तृतीयं. द्विकुलिजशब्दः, ष्ठन् प्रत्ययः, इक आदेशः, ङीषु प्रत्ययः, द्विकुलिजिकी इति रूपमस्ति. पूर्वं विकल्पेन तत्र लुक् लोपः अस्ति, तेन कारणेन तत्र लुक् अभावपक्षे ठञ् प्रत्ययः तु अस्ति एव. तर्हि ठञ् प्रत्ययपक्षे तु द्विकुलिच, ठञ्, ठञ् प्रत्ययस्य ईक, पुनः ङीप्, एवं द्विक् द्वै आदिवृद्धि, द्वैकुलिजिकी इति रूपं भवति. द्वैकुलिजिकी इति रूपं भवति, द्वैकुलिजिकी इति रूपं भवति इति आहत्य चत्वारि रूपाणि सन्ति. द्विकुलिजी, द्विकुलिजीना, द्विकुलिजिकी, द्वैकुलिजिकी इति रूपाणि भवन्ति. तत्र तावदुक्त्वा अग्रे गच्छामः वयम् इदानीं. सो अस्यांशवस्नप्रभृतयः इति, वंसनभृतयः इति, सो अस्य अंशवस्नभृतयः, सो अस्य अंशवस्न भृतयः इति अग्रिमं सूत्रम्. तत्र किं किम् अस्ति इति पश्यामः. सः अस्य अंशवस्नभृतयः इति त्रिपदं सूत्रम्.
सः अस्य अंशवस्नभृदयः. किञ्चित् अर्थपरिवर्तनम् अस्ति तत्र. इदानीं किञ्चित् भिन्नः विषयः, अंशः भागः, वसनं मूल्यं, भृतिः वेतनम् इति तस्य विवरणं दत्तम्. अत्र सूत्रे अंशशब्दस्य भागः इत्यर्थः, वसनं इत्यस्य मूल्यम् इत्यर्थः, भृति इत्यस्य वेतनम् इत्यर्थः. तर्हि प्रथमा समर्थप्रातिपदिकात् तत्र किं भवति, यथा विहितं तत्र प्रत्ययाः भवन्ति. तत्र कं यदि तत्र अंश वस्न भृति इति समानाधिकरणवाची भवति चेत् इति तत्र पश्यन्तु विवरणम् अस्ति. तत्र सः अस्य अंशः, तदस्य वसनं, सा अस्य भृतिः इत्यर्थेषु इति. सा अस्य अंशः, स इति प्रत्येकम् अंशादिषु अन्वेति. सा इति प्रत्येकम् अंशादिषु अन्वेति. सः अस्य अंशः इत्यर्थे, तत् अस्य वसनम् इत्यर्थे, सा अस्य भृतिः इत्यर्थे. लिङ्गत्रये अपि अस्ति, अंशः इति पुल्लिङ्गे, वसनम् इति नपुंसकलिङ्गे, अनन्तरं सा इति तत्र भृतिः इति स्त्रीलिङ्गे च. तर्हि सः अस्य अंशः, तद् अस्य वसनं, सा अस्य भृतिः इत्यर्थेषु प्रथमान्तात् यथाविहितप्रत्ययाः स्युः इति सूत्रार्थः. इति एवं सूत्रार्थः भवति. कथं भवति एकवारं पुनः पश्यामः. सूत्रार्थः कथमस्ति, सः अस्य अंशः, तद् अस्य वसनं, सा अस्य भृतिः इत्यर्थेषु प्रथमान्तात् यथा विहितं प्रत्ययाः स्युः इति तस्य अर्थः. अंशः भागः, अंशः भागः, वसनं मूल्यं, भृतिः वेतनं. पञ्च अंशः वसनो भृतिः वा अस्य इति पञ्चकः. पञ्च अंशो वसनो भृतिः वा अस्य इत्यर्थे पञ्चकः इति शब्दः. पञ्चकः इति शब्दः इसा यदा पञ्च अंशः वसनः भृतिः वा इत्यर्थे पञ्चन शब्दात् कन् प्रत्ययः भवति. संख्याया अतिशतन्तायाः कन् इति सूत्रं वयं गतदिवसे पठितवन्तः. संख्यायाः अतिशतन्तायाः कन् इति सूत्रेण तत्र कन् प्रत्ययः भवति. पञ्चशब्दात् पञ्च अंशः अस्य इत्यर्थे पञ्चकः, अथवा पञ्चवसनः अस्य इत्यर्थे पञ्चकः, पञ्चभृदि इत्यर्थे पञ्चकः. एवं कस्मिन् अर्थे पञ्चकन् पञ्चक नकारस्य लोपः, पञ्चन् इत्यस्य नकारस्य लोपः न लोपप्रातिपदिकान्तस्य इति. तर्हि पञ्चक इति रूपं भवति. पुनः किमस्ति तत्र तावदेव. तदस्य परिमाणम् इति अग्रिमं सूत्रं. तदस्य परिमाणम् इति अग्रिमं सूत्रम्. यद् सामान्यं सूत्रं, स्वतःपूर्णमस्ति सूत्रं. तेन कारणेन तत्र कः अर्थः भवति, तत्र परिमाणसमानाधिकरणवाचि प्रथमा समर्थप्रातिपदिकात् तत्र यथा विहितं प्रत्ययाः स्युः इत्यर्थः. यथा विहितं तदस्य परिमाणम् इत्यर्थे एकस्य, इदानीम् एकं यत् किमपि वस्तुविशेषं दर्शय, एतस्य परिमाणम् एतावदस्ति इत्यर्थे परिमाणम् इति. संख्या नास्ति अत्र, संख्यानपरिमाणं तद् वस्तुतः संख्या. तत्र पश्यतु तत्र तदस्य परिमाणमिति अस्मिन् अर्थे प्रथमान्तात् यथा विहितं प्रत्ययाः स्युः इत्यर्थः. अत्र अस्य सूत्रस्य वैशिष्ट्यं नाम अत्र संख्यापि परिमाणं भवति इत्यर्थः. अत्र तदपि एकं विशिष्टमस्ति. मनोरमकारः कथयति अत्र संख्यापि, कारणम् अन्यथा तत्र संख्या भिन्ना परिमाणं भिन्नम् अस्ति इति वयं कुत्र पठितवन्तः, अगोपुच्छसङ्ख्यापरिमाणादिति
सूत्रे वयं पठितवन्तः परिमाणमिति त्रिप्रकार उन्मानम् इत्यादि वयं पठितवन्तः तत्र तर्हि ततः संख्या भिन्ना इति पृथक् ग्रहणा संख्या न परिमाणमिति तथा अस्ति तथापि अत्र परिच्छेदकत्वात् संख्यापि परिमाणम् इति तत्र प्रमाणम् अग्रे संख्यायाः परिमाणेन विशेषणात् लिङ्गादिति अग्रिमं सूत्रं तस्य कृते प्रमाणम् तद् अग्रिमसूत्रपठनकाले वयं पश्यामः तर्हि एतस्य उदाहरणं पश्यामः प्रास्तिको राशिः प्रस्थं परिमाणम् अस्य इति प्रास्तिकः राशिः प्रस्थं परिमाणम् अस्य प्रस्थं परिमाणम् अस्य इत्यर्थे किं भवति प्रस्थं प्रस्थः परिमाणम् अस्य इत्यपि प्रस्थं परिमाणम् अस्य इत्यर्थे प्रास्तिकः राशिः राशिः इति समूहः यत्किमपि तत्र यत्किमपि भवति तत्र धनराशिः इत्यादि वयं प्रयोगं कुर्मः न राशिः नाम समूहः किमपि प्रास्तिकः राशिः तत्र प्रस्थिको राशिः इति तावदेकमेव उदाहरणमस्ति संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इति अग्रिमं सूत्रम् अग्रिमं सूत्रं दीर्घं सूत्रम् अस्ति वार्तिकसहितम् अहम् अत्र तिष्ठामि इदानीम् अद्य मम विद्युत् परिषत् सभा अपि अस्ति किञ्चित् शीघ्रं विश्वविद्यालयः गन्तव्यः अस्ति तेन कारणेन अहम् अद्य इदानीम् अत्र समापयामि सः पूर्वम् अद्य शुक्रवासरः अस्माकं सायङ्काले वाक्यपदीयवर्गः भविष्यति।